ओम श्री हरि। भगवान नारायण सबका मंगल करे। आज भद्र सूक्त का वाचन करेंगे। भद्र सूक्त जिसे स्वस्ति वाचन कहते हैं। ये मंत्र मूल रूप से ऋग्वेद के प्रथम मंडल के 89 सूक्त के अंदर ये मंत्र है। ये कुल 10 मंत्र हैं और ये मंत्र यजुर्वेद में भी है और अन्य सभी कर्मकांडी पुस्तकों में ये मंत्र पाए जाते हैं। किसी भी पूजा में, चाहे पूजा छोटी हो या बड़ी हो, इन मंत्रों के बगैर पूजा संभव ही नहीं होती, क्योंकि इन मंत्रों के द्वारा ही देवी देवताओं का आह्वान किया जाता है। अतः इन मंत्रों के वाचन से पूर्व शुद्धता का ध्यान रखा जाता है, जगह का ध्यान रखा जाता है कि जगह आपकी शुद्ध हो, और इनको मंत्रों को उच्चारण करते हुए खड़े होकर के हाथ जोड़ करके इन मंत्रों का उच्चारण करना चाहिए, क्योंकि वीडियो बनाते हुए खड़े होकर वीडियो आएगी नहीं, तो मैं बैठ के इन मंत्रों का ध्यान कर रहा हूँ। जब भी इन मंत्रों का उच्चारण करें, इससे पूर्व आपको त्रिआचमन, शुद्धिकरण और आसन शुद्धि, वो सारे मंत्रों का प्रोसेस करना होता है। उसके बाद ही इन मंत्रों का उच्चारण करना चाहिए। और इन मंत्रों का ध्यान कर रहा हूँ, सुनिए। ओम श्री गणेशाय नमः, श्री वेद पुरुषाय नमः, श्री सरस्वत्यै नमः, श्री इष्टदेवाय नमः। हरिः ओम आनो भद्राः क्रतवो जन्तु विश्वतो दब्धासो अपरीतास उद्विदाः देवानो यथा सदामृतवृधे आसन्न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्ऋजु यतां देवानागुंरा तिरभिनो निवर्ततां मा देवानां गुं सख्यमुपसे धीमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भागं मित्रमादितिं दक्षमस्त्रिधं अर्यमाणं वारुणगुं सोमामश्विना सरस्वतीना सुभगामयस्करत तन्नो वातु मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमासुतो मयो भुवस्तदस्मिना शृणोतं घृष्णया युवं मा तमीशानं जगतस्तस्थुखस्पतिं धियं जिन्मम वसेहुमहे वयं मा पुखानो यथा वेदसामसद्वृधे रक्षिता वायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो बृहदाश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेखादस्वा मारुतः पृश्निमातरः शुभं यावानो विदधे कुजग्मयः अग्निजिह्वा मानवः शूरचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमा च भिज्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनुभिर्वसे मही देवहितं यदायुः सतमिन्नु शरदो अन्ति देवा यत्रा नः जरसन्तनूनाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारि रिखतार्युर्गन्तोः अदितिर्दौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः। विश्वे देवा अदितेः पञ्चजना अदितिर्जातमदितिर्जनितं वा द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्ति सर्वगुं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। ओम शांतिः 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 सुशांतिर्भवतु। इसके पश्चात सभी देवताओं का आह्वान करने के बाद सभी देवी देवताओं को नमन किया जाता है। ओम श्रीमन महागणाधिपतये नमः, लक्ष्मी नारायणाभ्याम नमः, उमा महेश्वराभ्याम नमः, वाणी हिरण्यगर्भाभ्याम नमः, सची पुरंदराभ्याम नमः, मातृपितृ चरणकमलेभ्यो नमः, इष्ट देवताभ्यो नमः, कुल देवताभ्यो नमः, वास्तु देवताभ्यो नमः, ग्राम देवताभ्यो नमः, स्थान देवताभ्यो नमः, वास्तु देवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः, ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सिद्धि बुद्धि सहिताय श्रीमन महागणाधिपतये नमः। इन मंत्रों में जहाँ पर पू खा वर्ण आया है वहाँ पर स लिखा हुआ है। वैदिक विधि से जो एक स है इसको खा पढ़ा जाता है, इसलिए यहाँ पर पू खा प्रयोग किया है। तो इसका विशेष ध्यान रखें, जो भी वैदिक मंत्र होंगे उसका थोड़ा सा विधि अलग होती है। तो ये जो स है वो स न पढ़ के इसको खा पढ़ना है। ओम जय श्री।